श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 36 सर्गः। तत्तु माल्यवतो वाक्यं हितमुक्तं दशाननः न मर्षयति दुष्टात्मा कालस्य वशमागतः। स बद्ध्वा भ्रुकुटिं वक्त्रे क्रोधस्य वशमागतः अमर्षात् परिवृत्ताक्षः माल्यवन्तम् अथाब्रवीत्। हितबुद्ध्या यदहितं वचः परुषमुच्यते परपक्षं प्रविश्यैव नैतच्छ्रोत्रं गतं मम। मानुषं कृपणं रामम् एकं शाखामृगाश्रयं समर्थं मन्यसे केन त्यक्तं पित्रा वनालयम्। रक्षसामीश्वरं मां च देवतानां भयङ्करं हीनं मां मन्यसे केन ह्यहीनं सर्वविक्रमैः। वीरद्वेषेण वा शङ्के पक्षपातेन वा रिपोः त्वयाहं परुषाण्युक्तः परप्रोत्साहनेन वा। प्रभवन्तं पदस्थं हि परुषं कोऽभिधास्यति पण्डितः शास्त्रतत्त्वज्ञः विना प्रोत्साहनाद्रिपोः। आनीय च वनात् सीतां पद्महीनामिव श्रियं किमर्थं प्रतिदास्यामि राघवस्य भयादहम्। वृतं वानरकोटिभिः स सुग्रीवं स लक्ष्मणं पश्य कैश्चिदहोभिस्त्वं राघवं निहतं मया। द्वन्द्वे यस्य न तिष्ठन्ति दैवतान्यपि संयुगे स कस्माद्रावणो युद्धे भयम् आहारयिष्यति। द्विधा भज्येयमप्येवं न मेयं तु कस्यचित् येष मे सहजो दोषः स्वभावो दुरतिक्रमः। यदि तावत् समुद्रे तु सेतुर्बद्धो यदृच्छया रामेण विस्मयः कोऽत्र येन ते भयमागतम्। स तु तीर्त्वार्णवं रामः सह वानरसेनया प्रतिजानामि ते सत्यं न जीवन् प्रतियास्यति। एवं ब्रुवाणं संरब्धं रुष्टं विज्ञाय रावणं व्रीळितो माल्यवान् वाक्यं नोत्तरं प्रत्यपद्यत। जयासिषा च राजानं वर्धयित्वा यथोचितं माल्यवान् अभ्यनुज्ञातः जगामस्वं निवेशनम्। रावणस्तु सहामात्यः मन्त्रयित्वा विमृश्य च लङ्कायाम् अतुलां गुप्तिं
कारयामास राक्षसः। स व्यादिदेशपूर्वस्यां प्रहस्तं द्वारिराक्षसं दक्षिणस्यां महावीर्यौ महापार्श्वमहोदरौ। पश्चिमायाम् अथो द्वारि पुत्रम् इन्द्रजितं तथा व्यादिदेश महामायं बहुभिः राक्षसैर्वृतम्। उत्तरस्यां पुरद्वारि व्यादिस्य शुकसारणौ स्वयं चात्र भविष्यामि मन्त्रिणस्तानुवाचः। राक्षसन्तु विरूपाक्षं महावीर्यपराक्रमं मध्यमे स्थापयद्गुल्मे बहुभिः सह राक्षसैः। एवं विधानं लङ्कायाः कृत्वा राक्षसपुङ्गवः कृतकृत्यमिवात्मानं मन्यते कालचोदितः। विसर्जयामास ततः स मन्त्रिणः विधानमाज्ञाप्य पुरस्य पुष्कलम्। जयासिषा मन्त्रिगणेन पूजितः विवेश चान्तःपुरमृद्धिमन्महत्। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 36 सर्गः।